भविष्यपुराणम् उत्तरपर्व षड्विंशत्यधिकशततमोऽध्यायः। अपरसाम्भरायणीयव्रतमाहात्म्यवर्णनम्। युधिष्ठिरोवाच गृहस्थो मरणे प्राप्ते कथं त्यजति जीवितम् एतन्मे ब्रूहि गोविन्द परं कौतूहलं हि मे। श्रीकृष्ण उवाच नान्यदुष्कृष्टमुद्दिष्टं तज्ञैरनशनात् परं तस्याहं लक्षणं वक्ष्ये यज्जप्यं च मुमूर्षता। यादृग्रूपश्च भगवान् चिन्तनीयो जनार्दनः आसन्नमात्मनः कालं ज्ञात्वा प्राज्ञो युधिष्ठिर। निर्धूतमलदोषश्च स्नातो नियतमानसः समभ्यर्च्य हृषीकेशं पुष्पधूपादिभिस्ततः प्रणिपातैस्तवै पुण्यैर्गन्धैर्धूपैस्तु पूजयेत् दत्त्वा दानं च विप्रेभ्यो विकलादिभ्य एव च समर्प्य ब्राह्मणेभ्यश्च देवार्चाद्युपयोगी च बन्धुपुत्रकलत्रेषु क्षित्रधान्यधनादिषु मित्रवर्गे च राजेन्द्र ममत्वं विनिवर्तयेत्। मित्राण्यमित्रान् मध्यस्थान् परान् स्वांश्च पुनः पुनः अत्यर्थमपकारेण नोपकारेण चिन्तयेत्। ततश्च प्रयत्नः कुर्यात् उत्सर्गं सर्वकर्मणां शुभानां राजेन्द्र वाक्यं चेदमुदीरयेत्। परित्यजाम्यहं भोगान् त्यजामि सुहृदोऽखिलान् भोजनं हि मयोत्सृष्टम् उत्सृष्टमनोलेपनम् स्रग्भूषणादिकं ज्ञेयं दानमासनमेव च होमादये परार्थये ये च नित्यक्रमागताः नैमित्तिकास्तथा काम्याः श्राद्धधर्मादयोज्जिताः त्यक्ताश्चाश्रमिका धर्मा वर्णधर्मास्तथोज्जिताः पद्भ्यां कराभ्यां विहरन् कुर्वाण कर्म चोद्वहन् न पापं कस्यचिन्न्याय्याः प्राणिनः सन्तु निर्भयाः नभसे प्राणिनो ये जले ये च भूतले क्षितिर्विवरगा ये च पाषाणसम्पुटे धान्यादिषु च वस्त्रेषु शयनेष्वासनेषु च ते स्वयं तु विबुध्यन्ते दत्तं तेभ्यो भयं मया। न मेऽस्ति बान्धवः कश्चिद् विष्णुं मुक्त्वा जगद्गुरुम् मित्रपक्षे च मे विष्णोरधश्चोर्ध्वं तथा पुनः पार्श्वतो मूर्ध्नि हृदये बाहुभ्यां चैव चक्षुषोः श्रोत्रादिषु च सर्वेषु मम विष्णुप्रतिष्ठितः इति सर्वं समुत्सृज्य धृत्वा सर्वेशमच्युतं वासुदेवेत्यविरतं नाम देवस्य कीर्तयेत्। दक्षिणाग्रेषु दर्भेषु शेते वै प्राक्चिरास्तथा उदक्षिरा वा राजेन्द्र
चिन्तयन् जगतपतिं विष्णुं जिष्णुं हृषीकेशं केशवं मधुसूदनम् नारायणं नरं शौर्यं वासुदेवं जनार्दनं वाराहं यज्ञपुरुषं पुण्डरीकाक्षमच्युतं वामनं श्रीधरं कृष्णं नृसिंहम् अपराजितं पद्मनाभमजं श्रीशं दामोदरमधोक्षजम् सर्वेश्वरेश्वरं शुद्धं अनन्तं विश्वरूपिणं चक्रिणं गदीनं शान्तं शङ्किनं गरुडध्वजं किरीटकौस्तुभधरं प्रणमाम्यहमव्ययम् अहमस्मि जगन्नाथ मयि वासं कुरु द्रुतम् आवयोरन्तरं मास्तु समीराकाशयोरिव अयं विष्णोरयं शौर्येरयं कृष्ण पुरो मम नीलोत्पलदलश्यामः पद्मपत्राय तीक्ष्णः एष पश्यतु मामीशः पश्याम्यहमधोक्षजम् तं जपेदेकमनाः स्मरन् सर्वेश्वरं हरिम् आसीत् सुखदुःखेषु समो मित्रहितेषु च ॐ नमो वासुदेवाय इत्येतत् सततं जपेत् यथा यथा भवेत् कामस्तथा तन्नाम कीर्तयेत् ध्यायेच्च देवदेवेशं विष्णोरूपं मनोरमं प्रसन्ननेत्र भ्रूचक्र शङ्खचक्र गदाधरं श्रीवक्षसं सुमनसं चतुर्वक्त्रं किरीटिनं पीताम्बरधरं कृष्णं चारुकेयूरधारिणं चिन्तयेत्तु सदा रूपं मनः कृत्वैकनिश्चयम् यादृशेवा मनस्थैर्यं रूपे बध्नाति चक्रिणः तदेव चिन्तयेद्रूपं वासुदेवेति कीर्तयेत् इत्थं जपन् स्मरन् नित्यं स्वरूपं परमात्मनः अप्राणपरमोदारस्तच्चित्तस्तत्परायणः सर्वपातकयुक्तोऽपि पुरुषर्षभ प्रयाति देवदेवेशे लयमीड्यतमेच्युते यथाग्निस्तृणजातानि दहत्यनिलसङ्गतः तथा नशनसङ्कल्पः पुंसां पापं संशयम् युधिष्ठिर उवाच उत्क्रान्तिकाले भूतानां मुह्यन्ति चित्तवृत्तयः जराव्याधिविहीनानां किमुत्तव्याधिदोषिणाम् अत्यन्तवयसा दग्धो व्याधिना चोपपीडितः यदि स्थातुं न शक्नोति क्षितिस्थो दर्भसंस्तरे किमप्यन्योपायोऽस्ति न वा नशनकर्मणे वैकल्यं येन नाप्नोति तन्मे ब्रूहि जनार्दन त्वयोक्तं भगवन् ध्यानं तद्ब्रूहि मम तत्त्वतः ध्यानस्वरूपमखिलं कथयस्व जनार्दन श्रीकृष्ण उवाच नात्र भूमिर्न च कुशाः स्वस्तराश्च न कारणम्
चित्तस्यालम्बनीभूतो विष्णुरेवात्र कारणम् तिष्ठन् भुञ्जन् स्वपन् गच्छन्स्तथा धावन्नितस्ततः उत्क्रान्तिकाले गोविन्दं संस्मरन्स्तन्मयो भवेत् यं यञ्चापि स्मरन् भावं त्यजन् यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् प्रधानमन्त्रोक्तं वासुदेवस्य चिन्तनं यद्यत् पृष्टं त्वया ध्यानं तदेव कथयामि ते पुरा मे कथितं पार्थ मार्कण्डेयेन धीमता राज्योपभोगशयनासनवाहनेषु श्रीगन्धमाल्यमणिवस्त्रविभूषणेषु इच्छाभिलाषमतिमात्रमुदेति मोहात् ध्यानं तदात्तमिति सम्प्रवदन्ति तज्ञाः ध्यानं तदात्तमिति सम्प्रवदन्ति तज्ञाः सञ्चेदनैर्दहनताडनपीडनैश्च गात्रप्रहारदमनैर्विनिकर्तनैश्च यस्येह चेतसि याति न चानुकम्पा ध्यानं तु रौद्रमिति तत् प्रवदन्ति तज्ञाः सूत्रार्थमार्गनमहाव्रतभावनाभिर्बन्धप्रमोक्षगतिरागते हेतुचिन्ता पञ्चेन्द्रियाद्युपशमश्च शमश्च भूतेर्ध्यानं तु धर्म्यमिति तत् प्रवदन्ति सन्तः यस्येन्द्रियाणि विषयैर्न विवर्जितानि संकल्पनात्मजविकल्पविकारयोगैः तत्त्वेकनिष्ठहृदयो निभृतान्तरात्मा ध्यानं तु शुक्लमिति तत् प्रवदन्ति सिद्धाः आद्येतिर्गतो गतिश्च नियतं ध्याने तु रौद्रे सदा धर्म्ये देवगतिशुभं फलमहो शुक्ले च जन्मक्षयः तस्माज्जन्मरुजापहे हिततरे संसारनिर्वाहके ध्याने शुक्लतरे रजप्रमथने कुर्यात् प्रयत्नं बुधः समासहस्राणि तु सप्तवैजले दशैकमग्नौ पवने च षोडश गवां गृहे षष्टिरशीतिराहवे अनाशने भारत चाक्षया गतिः अनाशने भारत चाक्षया गतिः इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे साम्बरायणी व्रतवर्णनं नाम 26 उत्तरशततमोऽध्यायः।